స్టార్ట్. ఓం శ్రీ కృష్ణాయ. నా పేరు తన్విక. మా అమ్మ పేరు అశ్విని. మా డాడీ పేరు జగదీష్ రామ్. ఓం శ్రీ కృష్ణాయ పరమాత్మనే నమః. అత నవమోऽధ్యాయः. రాజవిద్యా రాజగుహ్యయోగः. శ్రీభగవానువాచ इदं दुते गुह्यतमं प्रवक्ष्याम्यनसूयवे। ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धदानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारमत्मनि। मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि पश्य मे न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थः ममात्मा भूतभावनः। यदाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तदा सर्वाणि भूतानि पश्यामीत्युपधारय। सर्वभूतानि कौन्तेय మత్స్తాని నాన్న. मत्तानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवसंप्रकृतेर्वशात् न च मां तानि कर्माणि उपद्नन्ति धनञ्जय। उदासीनवदासीनं यज- अ, ఆసక్తం. असक्तं तेषु कर्मसु अ, मया यक्षेण प्रकृतिः सूयते सचराचरं ते तु मामेव कौन्तेय जगद्विपरिवर्तते। यजन् अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितम् परं भावमजानन्तः मम भूतमहेश्वरम्। मोक्षामोक्षकर्माणः मोक्षज्ञानाभिचेतसः राक्षसीवासुरीं चैव प्रकृतिं मोहनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्तनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या मयि ते तेषु నిత్యయుక్త. नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वजो मुखम्। अहम् अहं क्रतुरहं यज्ञः स्वदाहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतं पिताहमस्य जगतः माता दाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्साम यजुरेव च
गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निदानं बीजमव्ययम् तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च ततश्चाहमर्जुन त्रैविद्यमां सोमपः पूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यवासदसुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मध्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः तथागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ताः यजन्त्य विधिपूर्वकम् यजन्त्यान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं क्रतुरहं अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामपि जानन्ति तत्तेनातश्रवन्ति ते यान्ति देवर्वता देवान् पितॄन् यान्ति पितॄन्वताः भूतानि यान्ति भूतेज्याः यान्ति मत्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्ता प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि तदासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यमम् अपि चेत् सुदुराचारः भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं गच्छति कौन्तेय प्रतिजानीहि न मे द्वेषोऽस्ति न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य एऽपि स्युः पापयोनयः स्त्रियो वैश्याः तथा शूद्राः तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणा पुण्याः भक्ता राजर्षयस्तथा तेऽपि अनित्यमसुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु
ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। మ్యూట్ లో ఉన్నారు పూర్ణిమ గారు. పూర్ణిమ గారు మీరు మ్యూట్ లో ఉన్నారండి.